ततो हैव विदां चकार ब्रह्मेति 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 सा ब्रह्मेति होवाच ततो हैव विदां चकार ब्रह्मेति सा ब्रह्मेति होवाच सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयध्वमिति ततो हैव विदां चकार ब्रह्मेति सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयध्वमिति ततो हैव विदां चकार ब्रह्मेति सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयध्वमिति ततो हैव विदां चकार ब्रह्मेति सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयध्वमिति ततो हैव विदां चकार ब्रह्मेति तस्माद्वा एते देवा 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 अतितरामिवान्यान् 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 तस्माद्वा एते देवा अतितरामिवान्यान् तस्माद्वा एते देवा अतितरामिवान्यान् तस्माद्वा एते देवा अतितरामिवान्यान् तस्माद्वा एते देवा अतितरामिवान्यान् देवान् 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 यदग्निर्वायुरिन्द्रः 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 तस्माद्वा एते देवा अतितरामिवान्यान् देवान् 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 यदग्निर्वायुरिन्द्रः ते ह्येनत् ते ह्येनत् ते ह्येनत् ते ह्येनत् नेदिष्ठं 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 ते ह्येनन्नेदिष्ठं ते ह्येनन्नेदिष्ठं ते ह्येनन्नेदिष्ठं ते ह्येनन्नेदिष्ठं पस्पृशुः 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 ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येनन्नेदिष्ठं पस्पृशुः देवान् यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येनत्प्रथमः ते ह्येनत्प्रथमः ते ह्येनत्प्रथमः ते ह्येनत्प्रथमः विदाञ्चकार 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 ब्रह्मेति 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 ते ह्येनद्विदाञ्चकार
ते ह्येन प्रथमो ते ह्येन प्रथमो विदाञ्चकार ते ह्येन प्रथमो विदाञ्चकार ते ह्येन प्रथमो विदाञ्चकार ते ह्येन प्रथमो विदाञ्चकार विदाञ्चकार ब्रह्मेति विदाञ्चकार ब्रह्मेति विदाञ्चकार ब्रह्मेति विदाञ्चकार ब्रह्मेति ते ह्येन प्रथमो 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 विदाञ्चकार ब्रह्मेति ते ह्येनन्नेदिष्ठं पस्पृशुः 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 ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिमान्यान् देवान् यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिवान्यान् देवान् यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिवान्यान् देवान् यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिवान्यान् देवान् यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येतत् प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिवान्यान् देवान् यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येतत् प्रथमो विदाञ्चकार ब्रह्मेति सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयध्वमिति ततो हैव विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिमान्यान् देवान् यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयध्वमिति ततो हैव विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिवान्यान् देवान् यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयध्वमिति ततो हैव विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिवान्यान् देवान् यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयध्वमिति ततो हैव विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिवान्यान् देवान् यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रः तस्माद्वा इन्द्रः तस्माद्वा इन्द्रः तस्माद्वा इन्द्रः अतितरामिवान्यान् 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 अतितरामिवान्यान्
देवान् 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 तस्माद्वा इन्द्रो अतितरामिवान्यां देवान् तस्माद्वा इन्द्रो अतितरामिवान्यान् देवान् तस्माद्वा इन्द्रो अतितरामिवान्यान् देवान् तस्माद्वा इन्द्रो अतितरामिवान्यान् देवान् सह्येनन्नेदिष्ठं पस्पर्श सह्येनन्नेदिष्ठं पस्पर्श सह्येनन्नेदिष्ठं पस्पर्श गुड सह्येनन्नेदिष्ठं पस्पर्श तस्माद्वा इन्द्रोदितरामिवान्यां देवान् सह्येनन्नेदिष्ठं पस्पर्श तस्माद्वा इन्द्रोऽधितरामिवान्यान् देवान् सह्येनन्नेदिष्ठं पस्पर्श तस्माद्वा इन्द्रोऽधितरामिवान्यान् देवान् सह्येनन्नेदिष्ठं पस्पर्श तस्माद्वा इन्द्रोऽधितरामिवान्यान् देवान् सह्येनन्नेदिष्ठं पस्पर्श सह्येनत् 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 सह्येन प्रथमो विदाञ्चकार ब्रह्मेति सह्येन प्रथमो विदाञ्चकार ब्रह्मेति सह्येन प्रथमो विदाञ्चकार ब्रह्मेति सह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रोदितरामिवान्यां देवान् यदग्नि देवान् सह्येनन्नेदिष्ठं पस्पर्श सह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रोऽधितरामिवान्यान् देवान् सह्येनन्नेदिष्ठं पस्पर्श सह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रोऽधितरामिवान्यान् देवान् सह्येनन्नेदिष्ठं पस्पर्श सह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रोऽधितरामिवान्यान् देवान् सह्येनन्नेदिष्ठं पस्पर्श सह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्यै दोनों में सा ब्रह्मेति सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयध्वमिति ततो महीयध्वमिति महीयध्वमिति ततो हैव विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अधितरामिवान्यान् देवान् यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रोऽधितरामिवान्यान् देवान् सह्येनन्नेदिष्ठं पस्पर्श सह्येन प्रथमो विदाञ्चकार ब्रह्मेति सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयध्वमिति ततो हैव विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अधितरामिवान्यान् देवान् यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रोऽधितरामिवान्यान् देवान् सह्येनन्नेदिष्ठं पस्पर्श सह्येन प्रथमो विदाञ्चकार ब्रह्मेति सा तस्यैष आदेशः तस्यैष आदेशः तस्यैष आदेशः तस्यैष आदेशः यदेतद्विद्युतो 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 यद्युतदा इति यद्युतदा इति यद्युतदा इति यद्युतदा इति विद्युतो व्यद्युतदा इति विद्युतो यद्युतदा इति विद्युतो यद्युतदा इति विद्युतो यद्युतदा इति यदेतद्विद्युतो व्यद्युतदा इति यदेतद्विद्युतो यद्युतदा इति यदेतद्विद्युतो यद्युतदा इति यदेतद्विद्युतो यद्युतदा इति
तस्यैष आदेशो यदेतद्विद्युतो व्यद्युतदा इति तस्यैषादेशो यदेतद्विद्युतो व्यद्युतदा इति तस्यैषादेशो यदेतद्विद्युतो व्यद्युतदा इति तस्यैषादेशो यदेतद्विद्युतो व्यद्युतदा इति इन्यमिषदा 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 इत्यधिदैवतम् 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 इन्यमिषदा इत्यधिदैवतम् इन्यमिषदा इत्यधिदैवतम् इत्यधि इत्यधिदैवतम् इन्यमिषदा इन्यमिषदा इत्यधिदैवतम् इन्यमिषदा इत्यधिदैवतम् इन्यमिषदा इत्यधिदैवतम् तस्यैष आदेशो यदेतद्विद्युतो व्यद्युतदा इति इन्यमीमिषदा इत्यधिदैवतम् तस्यैषादेशो यदेतद्विद्युतो व्यद्युतदा इति इन्यमिषदा इत्यधिदैवतम् तस्यैषादेशो यदेतद्विद्युतो व्यद्युतदा इति इन्यमिषदा इत्यधिदैवतम् तस्यैषादेशो यदेतद्विद्युतो व्यद्युतदा इति इन्यमिषदा इत्यधिदैवतम् तस्माद्वा इन्द्रो अतितरामिवान्यान् देवान् सह्येन नेदिष्ठं पस्पर्श सह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्यैष आदेशो यदेतद्विद्युतो व्यद्युतदा इति इन्यमिषदा इत्यधिदैवतम् तस्माद्वा इन्द्रो अतितरामिवान्यान् देवान् सह्येन नेदिष्ठं पस्पर्श सह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्यैषादेशो यदेतद्विद्युतो व्यद्युतदा इति इन्यमिषदा इत्यधिदैवतम् तस्माद्वा इन्द्रो अतितरामिवान्यान् देवान् सह्येन नेदिष्ठं पस्पर्श सह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्यैषादेशो यदेतद्विद्युतो व्यद्युतदा इति इन्यमिषदा इत्यधिदैवतम् तस्माद्वा इन्द्रो अतितरामिवान्यान् देवान् सह्येन नेदिष्ठं पस्पर्श सह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्यैषादेशो यदेतद्विद्युतो व्यद्युतदा इति इन्यमिषदा इत्यधिदैवतम् अथाध्यात्मम् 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 यदेतद्गच्छतीव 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 च यदेतद्गच्छतीव च यदेतद्गच्छतीव च यदेतद्गच्छतीव च मनो न चैतत् मनो न चैतत् मनो न चैतत् मनो न चैतत् यदेतद्गच्छतीव च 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 मनो न चैतत् उपस्मरति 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 अभीक्ष्णम् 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 संकल्पः संकल्पः संकल्पः
सङ्कल्पः न चैतदभीक्ष्णम् न चेतदभीक्ष्णम् न चेतदभीक्ष्णम् न चेतदभीक्ष्णम् सङ्कल्पः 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 न चैतदभीक्ष्णम् सङ्कल्पः न चेतदभीक्ष्णम् सङ्कल्पः न चैतदुपस्मरत्यभीक्ष्णम् न चेतदुपस्मरत्यभीक्ष्णम् उपस्मरत्यभीक्ष्णम् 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 न चैतदुपस्मरत्यभीक्ष्णम् सङ्कल्पः न चैतदुपस्मरत्यभीक्ष्णम् सङ्कल्पः न चैतदुपस्मरत्यभीक्ष्णम् सङ्कल्पः न चैतदुपस्मरत्यभीक्ष्णम् सङ्कल्पः यदेतद्गच्छतीव च मनो न चैतत् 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 यदेतद्गच्छतीव च मनो न चैतदुपस्मरत्यभीक्ष्णम् सङ्कल्पः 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 अथाध्यात्मम् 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 यदेतद्गच्छतीव च मनो न चैतदुपस्मरत्यभीक्ष्णम् सङ्कल्पः सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयध्वमिति ततो हैव विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिवान्यां देवान्यदग्निर्वायुरिन्द्रस्ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रोदितरामिवान्यां देवान् सह्येनन्नेदिष्ठं पस्पर्श सह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्यैष आदेशो यदेतद्विद्युतो व्यद्युतदा इति इन्यमिषदा इत्यधिदैवतम् अथाध्यात्मम् यदेतद्गच्छतीव च मनो न चैतदुपस्मरत्यभीक्ष्णम् सङ्कल्पः सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयध्वमिति ततो हैव विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिवान्यां देवान् यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं पस्पृशुः ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रो अतितरामिवान्यां देवान् सह्येनन्नेदिष्ठं पस्पर्श सह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्यैष आदेशो यदेतद्विद्युतो व्यद्युतदा इति इन्यमिषदा इत्यधिदैवतम् यथाध्यात्मम् अथाध्यात्मम् यदेतद्गच्छतीव च मनो न चैतदुपस्मरत्यभीक्ष्णम् सङ्कल्पः
सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयद्वमुति ततो हैव विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा हरितरामिवान्यान् देवान् निर्वायुरिन्द्रः तेह्येनन्नदिष्ठं तस्पृशुः स तेह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रो अधिकरामिवान्यान् देवान् स ह्येनन्नेदिष्ठं तस्पर्श स ह्येनप्रथमो विदाञ्चकार ब्रह्मेति तस्यैषादेशो यदेतद्विद्युतो यद्युतदा इति इन्द्रमिषदा इत्यधिदैवतम् अथाध्यात्मम् यदेतद्गच्छतीव च मनो न चैतदुपस्मरत्यभीषणं सङ्कल्पः सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयद्वमिति ततो हैव विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिवान्यान् देवान् यदग्निर्वायुरिन्द्रः ते ह्येनन्नेदिष्ठं तस्पृशुः ते ह्येनप्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रो अतितरामिवान्यान् देवान् स ह्येनन्नेदिष्ठं तस्पर्श स ह्येनप्रथमो विदाञ्चकार ब्रह्मेति तस्यैषादेशो यदेतद्विद्युतो विद्युतदा इति इन्द्रमिषदा इत्यधिदैवतम् अथाध्यात्मम् न चैतदुपस्मरत्यभीक्ष्णं सङ्कल्पः तद्धतद्वनं नाम तद्धतद्वनं नाम तद्धतद्वनं नाम तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् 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 तद्धतद्वनं नाम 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 तद्वनमित्युपासितव्यम् तद्धतद्वनं ध महाप्राण तत् हा तद्ध होगा ना तद्ध तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् तद्वनमित्युपासितव्यम् तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् तद्धतद्वनं नाम सुनिए तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् उतावल नहीं करना तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् आ गया तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेद स य एतदेवं वेद स य एतदेवं वेद स य एतदेवं वेद अभिहैनम् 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 स य एतदेवं वेद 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 अभिहैनम् सर्वाणि भूतानि सर्वाणि भूतानि सर्वाणि भूतानि सर्वाणि भूतानि स य एतदेवं वेद अभिहैनं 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 सर्वाणि भूतानि सर्वाणि भूतानि संवाञ्छन्ति सर्वाणि भूतानि संवाञ्छन्ति सर्वाणि भूतानि संवाञ्छन्ति सर्वाणि भूतानि संवाञ्छन्ति स य एतदेवं वेदाभिहैनं सर्वाणि भूतानि संवाञ्छन्ति स य एतदेवं वेद अभिहैनं सर्वाणि भूतानि संवाञ्छन्ति संवाञ्छन्ति संवाञ्छन्ति
स य एतदेवं वेद अभिधैनं सर्वाणि भूतानि संवाञ्छन्ति स य एतदेवं वेद अभिधैनं सर्वाणि भूतानि संवाञ्छन्ति स य एतदेवं वेद अभिधैनं सर्वाणि भूतानि संवाञ्छन्ति तद्धतद्वनन्नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेद अभिहैनं सर्वाणि भूतानि संवाञ्छन्ति तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेद अभिहैनं सर्वाणि भूतानि संवाञ्छन्ति तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेद अभिहैनं सर्वाणि भूतानि संवाञ्छन्ति तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेद अभिहैनं सर्वाणि भूतानि संवाञ्छन्ति अथाध्यात्मं यदेतद्गच्छतीव च मनो न चैतदुपस्मरत्यभीक्ष्णं सङ्कल्पः तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेदाभिहैनं सर्वाणि भूतानि संवाञ्छन्ति अथाध्यात्मं यदेतद्गच्छतीव च मनो न चैतदुपस्मरत्यभीक्ष्णं सङ्कल्पः तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेदाभिहैनं सर्वाणि भूतानि संवाञ्छन्ति अथाध्यात्मं यदेतद्गच्छतीव च मनो न चैतदुपस्मरत्यभीक्ष्णं सङ्कल्पः तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेदाभिहैनं सर्वाणि भूतानि संवाञ्छन्ति अथाध्यात्मं यदेतद्गच्छतीव च मनो न चैतदुपस्मरत्यभीक्ष्णं सङ्कल्पः तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेदाभिहैनं सर्वाणि भूतानि संवाञ्छन्ति उपनिषदं भो ब्रूहीति उपनिषदं भो ब्रूहीति उपनिषदं भो ब्रूहीति उपनिषदं भो ब्रूहीति उक्तात उपनिषत् उक्तात उपनिषत् उक्तात उपनिषत् उक्तात उपनिषत् उपनिषदं भो ब्रूहीति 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 उक्तात उपनिषत् ब्राह्मीं वाव ब्राह्मीं वाव ब्राह्मीं वाव ब्राह्मीं वाव ते उपनिषदं ते उपनिषदं ते उपनिषदं ते उपनिषदं अब्रूमेति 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 उपनिषदमब्रूमेति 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 ब्राह्मीं वावत उपनिषदं ब्राह्मीं वावत उपनिषदं ब्राह्मीं वावत उपनिषदं ब्राह्मीं वावत उपनिषदं ब्राह्मीं वावत उपनिषदमब्रूमेति ब्राह्मीं वावत उपनिषदमब्रूमेति ब्राह्मीं वावत उपनिषदमब्रूमेति ब्राह्मीं वावत उपनिषदमब्रूमेति उपनिषदं भो ब्रूहीति उक्तात उपनिषत् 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 ब्राह्मीं वावत उपनिषदमब्रूमेति
तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेदाभिहैनं सर्वाणि भूतानि संवाञ्छन्ति उपनिषदम्भो ब्रूहीति उक्तात उपनिषत् ब्राह्मीं वावत उपनिषदमब्रूमेति तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेदाभिहैनं सर्वाणि भूतानि संवाञ्छन्ति उपनिषदम्भो ब्रूहीति उक्तात उपनिषत् ब्राह्मीं वावत उपनिषदमब्रूमेति तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेदाभिहैनं सर्वाणि भूतानि संवाञ्छन्ति उपनिषदम्भो ब्रूहीति उक्तात उपनिषत् ब्राह्मीं वावत उपनिषदमब्रूमेति तद्धतद्वनं नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेदाभिहैनं सर्वाणि भूतानि संवाञ्छन्ति उपनिषदम्भो ब्रूहीति उक्तात उपनिषत् ब्राह्मीं वावत उपनिषदमब्रूमेति तपोदमः तस्यैतपोदमः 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 कर्मेति प्रतिष्ठा कर्मेति प्रतिष्ठा कर्मेति प्रतिष्ठा कर्मेति प्रतिष्ठा तस्यैतपोदमः कर्मेति प्रतिष्ठा तस्यैतपोदमः कर्मेति प्रतिष्ठा तस्यैतपोदमः कर्मेति प्रतिष्ठा तस्यैतपोदमः कर्मेति प्रतिष्ठा वेदाः सर्वाङ्गानि वेदाः सर्वाङ्गानि वेदाः सर्वाङ्गानि वेदाः सर्वाङ्गानि सत्यमायतनम् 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 वेदाः सर्वाङ्गानि सत्यमायतनम् वेदाः सर्वाङ्गानि सत्यमायतनम् वेदाः सर्वाङ्गानि सत्यमायतनम् वेदाः सर्वाङ्गानि सत्यमायतनम् तस्यैतपोदमः कर्मेति प्रतिष्ठा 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 वेदाः सर्वाङ्गानि सत्यमायतनम् यो वा एतामेवं वेद यो वा एतामेवं वेद यो वा एतामेवं वेद यो वा एतामेवं वेद अपहत्य पाप्मानम् अपहत्य पाप्मानम् अपहत्य पाप्मानम् अपहत्य पाप्मानम् अपहत्य पाप्मानमनन्ते अपहत्य पाप्मानमनन्ते अपहत्य पाप्मानमनन्ते अपहत्य पाप्मानमनन्ते यो वा एतामेवं वेद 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 अपहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये स्वर्गे लोके ज्येये स्वर्गे लोके ज्येये स्वर्गे लोके ज्येये प्रतितिष्ठति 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 स्वर्गे लोके ज्येये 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 प्रतितिष्ठति प्रतितिष्ठति यो वा एतामेवं वेद
अपहत्य पाप्मानमनन्ते लोके अनन्ते स्वर्गे लोके ज्येये प्रतितिष्ठति प्रतितिष्ठति यो वा एतामेवं वेद अपहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये प्रतितिष्ठति प्रतितिष्ठति यो वा एतामेवं वेद अपहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये प्रतितिष्ठति प्रतितिष्ठति यो वा एतामेवं वेद अपहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये प्रतितिष्ठति प्रतितिष्ठति तस्यैतपोदमः कर्मेति प्रतिष्ठा वेदाः सर्वाङ्गानि सत्यमायतनम् यो वा एतामेवं वेद अपहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये प्रतितिष्ठति प्रतितिष्ठति तस्यैतपोदमः कर्मेति प्रतिष्ठा वेदाः सर्वाङ्गानि सत्यमायतनम् यो वा एतामेवं वेद अपहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये प्रतितिष्ठति प्रतितिष्ठति तस्यैतपोदमः कर्मेति प्रतिष्ठा वेदाः सर्वाङ्गानि सत्यमायतनम् यो वा एतामेवं वेद अपहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये प्रतितिष्ठति प्रतितिष्ठति तस्यैतपोदमः कर्मेति प्रतिष्ठा वेदाः सर्वाङ्गानि सत्यमायतनम् यो वा एतामेवं वेद अपहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये प्रतितिष्ठति प्रतितिष्ठति अथाध्यात्मम् यदेतद्गच्छतीव च मनो न चैतदुपस्मरत्यभीक्षम् सङ्कल्पः तद्ध तद्वनम् नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेद अभिहैनम् सर्वाणि भूतानि संवाञ्छन्ति उपनिषदम्भो ब्रूहीति उक्तात उपनिषत् ब्राह्मीं वावत उपनिषदमब्रूमेति तस्यैतपोदमः कर्मेति प्रतिष्ठा वेदाः सर्वाङ्गानि सत्यमायतनम् यो वा एतामेवं वेद अपहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये प्रतितिष्ठति प्रतितिष्ठति अथाध्यात्मम् यदेतद्गच्छतीव च मनो न चैनदुपस्मरत्यभीक्ष्णम् सङ्कल्पः तद्ध तद्वनम् नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेद अभिधेयम् सर्वाणि भूतानि संवाञ्छन्ति उपनिषदम्भो ब्रूहीति उक्तात उपनिषत् नाम्नीं वावत उपनिषदम् ब्रूमेति तस्यैतपोदमः कर्मेति प्रतिष्ठा वेदाः सर्वाङ्गानि सत्यमायतनम् यो वा एतामेवं वेद अपहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये प्रतितिष्ठति प्रतितिष्ठति अथाध्यात्मम् यदेतद्गच्छतीव च मनो न चैनदुपस्मरत्यभीक्ष्णम् सङ्कल्पः तद्ध तद्वनम् नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेद अभिधेयम् सर्वाणि भूतानि संवाञ्छन्ति उपनिषदम्भो ब्रूहीति उक्तात उपनिषत् ब्राह्मीं वावत उपनिषदमब्रूमेति तस्यैतपोदमः कर्मेति प्रतिष्ठा वेदाः सर्वाङ्गानि सत्यमायतनम् यो वा एतामेवं वेद अपहत्य पाप्मानमनन्ते सर्वे लोके ज्येये प्रतितिष्ठति प्रतितिष्ठति अथाध्यात्मम् एतद्गच्छतीव च मनो न चैनदुपस्मरत्यभीक्ष्णम् सङ्कल्पः तद्ध तद्वनम् नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेद अभिधेयम् सर्वाणि भूतानि संवाञ्छन्ति उपनिषदम्भो ब्रूहीति उक्तात उपनिषत् ब्राह्मीं वावत उपनिषदमब्रूमेति तस्यैतपोदमः कर्मेति प्रतिष्ठा
वेदाः सर्वाङ्गानि सत्यमायतनम् यो वा एतामेवं वेद अपहत्य पाप्मानमन्ते स्वर्गे लोके जेये प्रतिष्ठति प्रतिष्ठति। पूरा देखिए। अथ चतुर्थः खण्डः। सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजयेमहि यध्वमिति ततो हैव विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिवान्यां देवान् यदग्निर्वायुरिन्द्रस्ते ह्येनन्नेदिष्ठं वस्पृशुः ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रोदितरामिवान्यां देवान् स ह्येनन्नेदिष्ठं वस्पर्श स ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्यैष आदेशो यदेतद्विद्युतो व्यद्युतदा इति इन्यमिषदा इत्यधिदैवतम् अथाध्यात्मम् यदेतद्गच्छतीव च मनो न चैतदुपस्मरत्यभीक्ष्णम् सङ्कल्पः तद्ध तद्वनम् नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेद अभिहैनं सर्वाणि भूतानि संवाञ्छन्ति उपनिषदं भो ब्रूहीति उक्तात उपनिषत् ब्राह्मीं वावत उपनिषदमब्रूमेति तस्यैतपोदमः कर्मेति प्रतिष्ठा वेदाः सर्वाङ्गानि सत्यमायतनम् यो वा एतामेवं वेद अपहत्य पाप्मयो वा एतामेवं वेद अपहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये प्रतिष्ठति प्रतिष्ठति इति चतुर्थः खण्डः। अथ चतुर्थः खण्डः। सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजयेमहि यद्वमुदि ततो हैव विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिवान्यान् देवान् यदग्निर्वायुरिन्द्रः ह्येनन्नेदिष्ठं वस्पृशुः ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रोऽतितरामिवान्यान् देवान् स ह्येनन्नेदिष्ठं वस्पर्श स ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्यैषादेशो यदेतद्विद्युतो यद्वितदा इति इत्यधिदैवतम् अथाध्यात्मम् यदेतद्गच्छतीव च मनो न चैनदुपस्मरत्यभीक्ष्णम् सङ्कल्पः तद्ध तद्वनम् नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेद अभिधेयम् सर्वाणि भूतानि संवाञ्छन्ति उपनिषदम् भो ब्रूहीति पुरातोपनिषत् ब्राह्मी वावत उपनिषदमब्रूमेति तस्यैतपोदम् कर्मेति प्रतिष्ठा वेदाः सर्वाङ्गानि सत्यमायतनम् यो वा एतामेवं वेद अपहत्य पाप्मानमनन्ते स्वर्गे लोके जेये प्रतिष्ठति प्रतिष्ठति इति चतुर्थः खण्डः। सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजयेमहि यद्वमिति ततो हैव विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिवान्यान् देवान् यदग्निर्वायुरिन्द्रस्ते ह्येनन्नेदिष्ठं वस्पृशुः ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रोऽतितरामिवान्यान् देवान् स ह्येनन्नेदिष्ठं वस्पर्श स ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्यैषादेशो यदेतद्विद्युतो विद्युतदा इति इन्यमिषदा इत्यधिदैवतम् अथाध्यात्मम् यदेतद्गच्छतीव च मनो न चैनदुपस्मरत्यभीक्ष्णम् सङ्कल्पः तद्ध तद्वनम् नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेदाविहैनम् सर्वाणि भूतानि संवाञ्छन्ति उपनिषदम् भो ब्रूहीति उक्तात उपनिषत् ब्राह्मीं वावत उपनिषदमब्रूमेति
यस्यैतपोदमः कर्मेति प्रतिष्ठा वेदाः सर्वाङ्गानि सत्यमायतनम् यो वा एतामेवं वेद अपहत्य पाप्मानमनन्ते स्वर्गे लोके ज्ञेये प्रतिष्ठति सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विदे महीयद्गम्यति ततो हैव विदाञ्चकार ब्रह्मेति तस्माद् वा एते देवातिधरामिमान्यान् देवान् यदग्निर्वायुरिन्द्रः तेनेन तस्माद् वा इन्द्रो यदरामिवान्यान् देवान् स ह्येन न्यदिष्टं स्पर्श स ह्येन प्रथमो ब्रह्मेति तस्यैषादेशो यदेतद्विद्युतो विद्युतरा इति इन्द्यंशदा इत्यभिधीयतम् अथात्मम् यदेतद्गच्छतीव च मनो न चैदनुपस्मरत्यभीक्ष्णम् सङ्कल्पः तद्वनम् नाम तद्वनमित्युपासितव्यम् स य एतदेवं वेदाभिहैनम् सर्वाणि भूतानि संवाञ्छन्ति उपनिषदम् भो गुरुगीते उक्तादोपनिषत् ब्राह्मी कालोपनिषदम् गुरुमेति तस्यैतपोदमः कर्मेति प्रतिष्ठा वेदा सर्वाङ्गानि सत्यमायतनम् यो वा एतामेवं वेद अपहत्य पाप्मानमनन्ते स्वर्गे लोके ज्ञेये प्रतिष्ठति इति चतुर्थः खण्डः।